मुख्य आकर्षणः नाटकमस्ति। इदानीं वयम् एकं नाटकं पश्यामः। नाटकस्य कृते वयम् एकां सम्भाषणकक्षायां चलामः। तत्र फैन्सी ड्रेस रीत्यानुसार वेशभूषां धारित्वा चन्द्रमायाः उपरि मन्थनं चलति। नाटकस्य नाम अस्ति चन्द्रमन्थनम्। नाटकस्य कृते अहम् उषा भगिनीं कुसुम भगिनीं च निवेदयामि यत् स्वसमूहेन सह आगत्य नाटकस्य सञ्चालनं कुर्यात्। भगिनी द्वय। नमो नमः। उषा भगिनी, नाटकस्य पात्राः सिद्धा वा? आं भगिनी, किन्तु दर्शकाः जानीयुः यत् नाटके अपि सम्भाषणवर्गस्य दृश्य अस्ति। सम्भाषणवर्गे सम्भाषणवर्ग? दर्शकाः समापन समारोहे अपि सम्भाषण कक्षायाः अनुभवं प्राप्स्यन्ति। न भगिनी, एतस्मिन् वर्गे तु अध्यापिका महोदया फैंसी परिवेशे चन्द्रयान चर्चाम् आयोजति। दर्शकाः अस्माकं नाटकस्य सम्भाषण वर्गे बालकाः, युवानः, वृद्धाः च सन्ति। चन्द्रयान विषये सर्वेषां दृष्टिकोणः भिन्नः भिन्नः अस्ति। कस्याचित् वैज्ञानिकः दृष्टिकोणः, कस्याचित् पौराणिक दृष्टिकोणः अस्ति। अतः नाटके चन्द्रस्य मन्थनं भविष्यति। भगिनी, नाटकस्य कृते दर्शकाः बहु उत्सुकाः सन्ति। कक्षायाः समय अपि अभवत्। तो सर्वे सीट बेल्ट धारयतु। वयं चन्द्रयाने न गच्छामि भगिनी। भगिनी, दर्शकानां मस्तिष्कस्य रोलर कोस्टरम् अनुभवम् अवश्य भविष्यति। ध्यानेन शृण्वन्तु च पश्यन्तु चन्द्रमन्थन। प्रयति अनिशे फलिकते चन्द्रम् वाग्दान मात्रं यावत् कालं पर्यन्तम् अस्ति तावत् कालं चन्द्रतारकादीनाम् आनन्दः अवनि भगिनी। तदनु विवाहस्य पश्चात् आकाश महोदये एवमेव गास्यति। कथं कथं मनोरमा भगिनी? गायतु गायतु मनोरमा भगिनी। अन्येष्येऽपिष्टं चन्नचूर्णं तिक्मरीचं पलाण्डु च स्वादु शुभम् उष्णतैलस्य क्रियतां सज्जाद्वया उष्णतैलस्य क्रियतां सज्जाद्वया अयि प्रिये रचय ननु पक्वटम्। अयि मनोरमा भगिनी, यदि चन्द्रानयन सीमामं वार्ता यदि आकाश महोदय पूर्वमेव करिष्यत् तर्हि भारतदेशस्य चन्द्रयान तृतीय प्रेषणे 15,000 रूप्यकोटिकाणां व्ययो न भविष्यत्। चन्द्र स्वयमेव पृथिव्याम् आहा महान आनंद। अध्यापिका महोदया तु अद्य बहु विलम्बं करोति। चन्द्रयान तृतीयस्य चर्चा कदा प्रारम्भः भविष्यति? सुनिधि भगिनी, चन्द्रयानस्य चर्चायां भवती किं भविष्यति? अहं तु न कथयामि कीदृशी वैज्ञानिकी भविष्यामि। भवन्तः मम विचारान् चोरिष्यन्ति। अरे, उष्णं बहु वर्तते। अत्र चन्द्रे कियत् विशालं दिनं भवति। आनंद महोदय, भवान् प्रज्ञानस्य भूमिकां निर्वहति किम्? किञ्चित् रोमहर्षं प्रच्छादयतु सुनिधि भगिनी। अध्यापिका महोदया तु आगच्छेत्। संभवतः अध्यापिका महोदया प्रज्ञानं संस्कृतं शिक्षयितुं चन्द्रं गतवती। शोभनमेव अस्ति। चन्द्रे अपि जनाः संस्कृतं ज्ञास्यन्ति।
तदा विचारेषु शुद्धता भविष्यति। संस्कृतम् एवं हृदयात् हृदयं गन्तुं मार्गः अस्ति। गंगाबा, चंद्रे जनाः एव न सन्ति, तदा हृदयमेलनं कथं भविष्यति? अन्यच्च अरे! प्रधानं तु तन्तुपेटुका अस्ति, एषः अस्माकमिव मनुष्यः नास्ति। अरे तथापि प्रज्ञानं तत्र प्रस्तरैः सह वार्तां करिष्यति किम्? आं गङ्गावा, प्रज्ञानः तत्र भ्रमणं कृत्वा ततः प्रस्तरखण्डान् आनेष्यति। खनिजं प्राप्तुं चन्द्रतलं निरीक्षयते। जलस्य अन्वेषणमपि करिष्यति न? पश्यतु पश्यतु, अधुना सर्वे घटं शिरसि निधाय जलम् आनेतुं चन्द्रं यास्यन्ति। हा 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 हा। किन्तु गंगाबा तो न दृश्यते। गंगाबा कुत्र अस्ति? अहम् भवत्या अत्र अस्मि। आम् आम् इदानीं अरे। दृश्यते। हा, अरे नैव गङ्गाबा, यदि चन्द्रे जलं प्राप्यते तर्हि वयमेव निवासं कर्तुं चन्द्रे एव गमिष्यामः। चल प्रियवर चल, चन्द्रमसतीर चल, वयं वयं सज्जाः सज्जाः चल। चल अवनी, भवती अपि आगमिष्यति न? त्वम् अहं तथा। अपरः कः? कथयतु अवनी। अपरा मम माता। अये आकाश, मम मातुः गृहम् अस्माकं समक्षम् एव भवेत्, तथा करणीयम्। वयम् अत्रैव पृथिव्याम् एव सुखिनः। नमो नमो नमः नमः अध्यापिका। आगच्छति। नमः। नमो नमः। नमो नमः। किम् अभूत्? अद्य सर्वे महानन्दिता सन्ति। महोदय, अद्य अस्माकं पादाः पृथिव्यां न सन्ति। महोदय, अद्य वयं सर्वे चन्द्रे स्मः। तिष्ठतु, तत्रैव तिष्ठतु। तर्हि चन्द्रात् अवतरणेनैव चन्द्रयान तृतीय विषये चर्चाया आरम्भं कुर्मः। महोदय महोदय, अहं प्रारम्भं करोमि वा? आं सुनिधि भगिनी। अहम् इसरो वैज्ञानिकः, चन्द्रयानः तृतीय सञ्चालकः मोहन कुमारः। अहं तु पूर्वमेव ज्ञातवती सुनीति भगिनी। तिष्ठतु। तदा तु भवद्भ्यः निर्देशं प्रदातुम् अहम् इसरो निर्देशकः एस् सोमनाथः भवामि। मोहन महोदय, चन्द्रयान तृतीयम् एतस्मिन् वर्षे प्रेषणीयमेव। सोमनाथ महोदय, पृथ्वीतः चन्द्रः 3,64,000 किलोमीटर दूरे अस्ति। अस्माकं विक्रम लेण्डरे चन्द्रयानं 40 दिनैः तावत् दूरं यात्रां कर्तुं प्रभवति। 40 दिनानि विक्रम लैंडर शक्तेन यात्रा करिष्यति वा? अस्माकं पितामहः पूर्वकाले एकस्मात् ग्रामात् अन्यनगरं 340 दिनैः प्राप्नोति स्म। अलमल्लं गंगाबा राघोबा, अस्माकं चन्द्रयानं सकिटिका नास्ति। 1 सेकेंड मात्र काले 1.5 किलोमीटर गच्छति। अस्माकं सूर्यदेवः तु 12 अश्वयुक्तं रथम् आरोह्य प्रतिदिनं पृथ्वीम् आगच्छति। सायंकाले अंधकारम् अत्र परित्यज्य स्वस्थानं गच्छति च। वयं इन्धनेन रचित्वा पृथ्वी चन्द्रयोः गुरुत्वाकर्षणम् उपयोगं करिष्यामः। केवलम् 1,690 किलोग्राम इन्धनेन चन्द्रं प्राप्स्यामः। एतत् इसरो वैज्ञानिकानां महत् अन्वेषणम् अस्ति। सुनिधि भगिनी,
तिष्ठतु आकाश महोदय, अग्रे राघोबायाः तर्कस्य समाधानम् आवश्यकम्। राघोबा, चन्द्रयान तृतीयं विज्ञानस्य विषयः अस्ति। एवं तु लक्ष्मी उलुकं, गणेशः मूषिकं, विष्णुः गरुडं, ब्रह्मा हंसं, शिवश्च नन्दिं समारुह्य सुपरसोनिक गत्या यात्रां कुर्वन्ति। किन्तु एतत् सर्वं वेदज्ञानम् अस्ति। भगवान् शिवस्तु कैलासे साधनायां संलग्नः अस्ति, तेन यत्र तत्र गन्तुम् आवश्यकता नास्ति। भवन्तः जानन्ति किम् यत् भगवान् शिवः चन्द्रदेवं स्वमस्तके धारयति? किमर्थम्? किमर्थं गङ्गावा किमर्थं गङ्गावा राघोबा? समुद्र मन्थनात् उत्पन्नं विषं पीत्वा शिवस्य शरीर अतीव उष्णता अभवत्, तथा च चन्द्रः अतीव शीतलः। न एतत् कारणेन न, वस्तुतः चन्द्रस्य श्वशुर ब्रह्मपुत्र दक्षस्य क्रोधात् रक्षणार्थं भगवान् शिवः तं चन्द्रं स्वमस्तके धारितवान्। श्वशुरस्य कीदृशः क्रोधः? चन्द्रः किं कृतवान्? चन्द्रस्य समस्ताः 27 पत्न्यः दक्षस्य पुत्र्याः आसीत्, किन्तु सा तासु पत्नीषु केवलं रोहिण्याम् अधिकं स्नेहितः स्म। ततः दक्षः चिन्तितवान् यत् चन्द्रः तस्य शेषपुत्रीभिः सह अन्यायं करोति। ततः दक्षेण अभिशप्तः चन्द्रः मालिन्यं प्राप्य शनैः शनैः पृथ्वीतः लुप्तप्रायः इव अभवत्। ततः शिवः चन्द्रं स्वमस्तके धारयित्वा तम् अरक्षत्। वयं चन्द्रयानस्य चर्चां कुर्वाणः, पौराणिककालं सम्प्राप्तः। अहम् एतस्यां चर्चायां वेदस्य भूमिकायाम् अस्मि, अतः वेदवाणी भूत्वा इतिहासं कथयिष्यामि एव। किन्तु चन्द्रयान चर्चायां वेदैः वेदाः विज्ञानं च पृथक् कुत्र सन्ति? वेदेषु तु चन्द्र नक्षत्रादीनां सम्पूर्णं गणितमस्ति। एतत् तु सत्यम्। ऐन्स्टीन् महोदयः अपि भगवद्गीतायाः अध्ययनम् अकरोत्। गङ्गावा, चन्द्रस्य चर्चायां भवति का? अहं तु चन्द्रे सोमरसपानं कारयिष्यामि। सोमरसः इति किं गङ्गावा? सोमरसः पानमात्रेण तादृशीं चेतनां प्रबोधयति यया भगवान् प्राप्तिः भवितुम् अर्हति। पूर्वम् अत्र संस्कृत संभाषण वर्गे सर्वान् सोमरसं पाययतु गङ्गावा। अत्र कक्षायां तु नित्यं संस्कृत संभाषणेन श्रवणेन च सोमरसपानं भवत्येव। गङ्गाबा, वाह, किम् उक्तवती भवती? एतत्तु सत्यम्। चन्द्रे तु इदानीं प्रज्ञानविक्रमयोः कृते सोमरसपानस्य आवश्यकता अस्ति। रसं मन्थनन्ति मनोमन्थनं भवति। अहं मनोमन्थनेनैव प्रभुदर्शनं प्राप्स्यामि। अति उष्णता अस्ति, सोमरस आवश्यकः। अस्माकं प्रज्ञानः सोमरसेन नैव सूर्यात् ऊर्जां प्राप्नोति। अरे अलं भवत्याः, सूर्यस्य ऊर्जया चन्द्रस्तु समुद्रस्य तरङ्गान् मादयितुं शक्नोति। तस्य दर्शन मात्रेण हृदयं शीतलं भवति। बालकानां कृते मातुलः, स्त्रियाणां कृते प्रेयसीरूपः। गङ्गावा तु मुग्धा, सोमरसस्य प्रभावः आरोहति। उष्णता अत्यधिका अस्ति, सोमरस। एतादृशे शीतले अपि चन्द्रे कस्मैचित् उष्णता? गङ्गावा, चन्द्रे दिनरात्रयोः तापमाने महदन्तरं भवति। आतपः
अहं केवलम् एकस्य चन्द्रदिनस्य जीवनं प्राप्तवान्। एकं चन्द्रदिनं भिन्नम् अस्ति किम्? आम सोमनाथ महोदय, एकं चंद्रदिनम् अर्थात पृथिव्याः 14 दिनानि। एतावत् सुदीर्घं दिनम्? कुत्र अस्ति सुदीर्घं दिनं? मोहन महोदयेन एकस्मिन् दिने तावत् सुदीर्घा कार्यसूची प्रदत्तः अस्ति यत् न जाने सोमरसस्य उत्सवं कदा करिष्यामि। अस्तु आनन्दः। चेत् आकाशः, अवनी च चन्द्रयान चर्चायां कस्यां भूमिकायां स्तः? वासिभ्यः रिपोर्टर आकाशस्य अवन्याश्च नमस्कारः। त्रिभिर्दिवसैः चन्द्रस्य आर्बिट् मध्ये दृश्यमानात् UFO तः अतिविचित्र आयतफलकी एलियन चन्द्रस्य दक्षिणतटे अवतारिता। अवतरण समकालम् एव सा विचित्रा विदेशी आयातफलकी एकं बालकं प्रसूतवती। स आयातफलकी बाल एलियन चन्द्रस्य धरित्रीति प्रस्तरखण्डान् एकत्रीकुर्वन् दृष्टः। अनुमीयते यत् प्रस्तरखण्डैः सः विदेशी चन्द्रवासीषु आक्रमणं करिष्यति। का चन्द्रवासिनः भीताः सन्ति, किन्तु कस्मादपि आक्रमणार्थं सजगता अस्ति। अवनी किम् अन्यग्रहात् आगन्ता विदेशिक्याः दृष्टिः चन्द्रे स्थिते सोमरसकुण्डे अस्ति, अथवा चन्द्रस्य सुन्दरतया मोहिता एषा चन्द्रम् अपहृत्य नेतुम् इच्छति। अधुना सुपुष्टसूत्रे ज्ञातं यत् एषः पृथ्वीग्रस्थे भारतदेशे इसरो वैज्ञानिके निर्मितः प्रज्ञान अस्ति। भारतदेशस्य नाम श्रुत्वा चन्द्रवासिनो जनाः आश्वस्ताः जाताः। अहम् आकाश, एषः तु चन्द्रवासिनां कृते सौभाग्यस्य विषयः यत् भारतदेशेन अन्वेषणाय चन्द्रस्य चयनं कृतम्। चन्द्रवासिनः भारतस्य बालीवुड प्रत्यये कॉपीराइट अधिकार प्रतिष्ठितुम् इच्छन्ति। कीदृशे कॉपीराइट? चन्द्रस्य नाम्ना अनेक गीतानि बॉलीवुड मध्ये रचितवान् सन्ति। चलो दिलदार चलो, चांद के पार चलो। रॉयल्टी करपि आवश्यकी। आकाश, एकस्मिन् दिने तु भारतदेशे सर्वाः स्त्रियः सज्जिता भूत्वा चन्द्रं प्रतीक्षन्ते। एते न जानन्ति यत् करकचतुर्थ्यां पतिना यथा कथमपि तत्र पत्नी समीपे प्राप्तव्यमेव भवति। वास्तविकी समस्या एषा अस्ति यत् यदि चन्द्रदर्शनं न स्यात् तदा पत्न्याः भोजनस्य अप्राप्तिः। चन्द्रस्य दक्षिणध्रुवः आकाशीयकालिना आवृत्तं भविष्यति। आकाशं तु नीलवर्णं भवति इति सर्वे जानन्ति। किन्तु महोदय, चन्द्रा तु आकाशं सर्वथा कृष्णवर्णमेव दृश्यते। सः श्रान्तः भवति, शयनं कर्तुम् इच्छति। सपितु राजन्, कोऽपि आलोलिका गायतु। भो चन्द्रिके लुप्ता भव, एक क्षणं तिष्ठ त्वव, नेत्र तु ते निद्रावशे, मेरा जन सुप्तो भव, उत्सङ्गे मां श्रुमामि, गायामि पूर्णरात्रि अलोलिका अलोलिका। गंगा वा नै प्रज्ञानः, अधुना अपि प्रज्ञानस्य कानिचित् कार्याणि अवशिष्टानि। नारायण नारायण। अधुना चन्द्रयानस्य चर्चायां नारदः कुतः आयातः? ब्रह्मा तदेव प्रतीक्षायां वर्तते यत् यो हि मनुष्यः मया निर्मितः
स मत्पेक्षया उत्तमं मनुष्यं कथमिव निर्मास्यति तर्हि स सूचनीयो यत् प्रज्ञानश्वस्तनं सूर्यं कदाचित् एव पश्येत्। किन्तु प्रज्ञानः स्वकार्यं समापितवान् एव एकदिनस्यैव तस्य कार्यमासीत्। चंद्रे यत्र विक्रमस्य सॉफ्ट लैंडिंग अभूत् समस्ते देवलोके अभिप्रकम्पः अस्ति विष्णोः शय्या अपि प्रकम्पिता जाता चंद्रे अभिप्रकम्पेन शिवस्य मस्तिष्के अपि कंपनानि आरब्धानि। चंद्रमौले जटाधारिणः शिवस्य कस्मात् भयम्? भयं चन्द्रात् नास्ति अपि तु चन्द्रस्य चापल्येन अस्ति। चन्द्रः चपलः अस्ति वा? गणपतेः कथा न स्मरति किम्? चन्द्रः गणपतिम् अतुदत् वा? अस्माकं बप्पां जानाति न यत् कीदृशी भोजने रुचि अस्ति? नारायण नारायण एकदा बापा भोजन पानादिकं कृत्वा अंधकारे स्वकीयं विशालं उदरं गोपयन् आसीत्। तदानीम् अस्माकं दुष्टक्रीडी चन्द्रः परिहासम् अकरोत्। बापा तु कुपितो जातः चन्द्रं मलिनम् अकरोत्। किन्तु यदि चन्द्रः धरित्र्यां न आगमिष्यत् तदा संसारे पापाचरणं प्रवर्धिष्यत्। तु बापा द्वारा चन्द्राय शून्यात् पूर्णः पूर्णात् च शून्यः कथं भवितव्यम् इति कला प्रदत्ता। अनेन मानवाय शिक्षां दत्तवान् यत् यदपि शून्यम् अस्ति तदेव पूर्णमपि अस्ति। अनयोः उभयोः भेदस्तु दृष्टे भेदमात्रम्। वेदस्य कथा तु बहु रुचिकराः अस्ति किन्तु आतपः। नारायण नारायण अधुना तु देवलोके चन्द्रयान तृतीयस्य प्रेषणोद्देश्यस्य अन्वेषणं प्रचलति। देवानां मनुष्येभ्यः अधुना किं भयम्? मनुष्यस्य मस्तिष्कं रचनां कृत्वा ब्रह्मा अपि स्वरचना चातुरस्य प्रशंसातः न विरमति। नारायण नारायण नराय मस्तिष्केन सह ऋषिमुनिभ्यः तादृशाः संस्काराः प्राप्ताः। यही सः नरात् नारायणः भवितुं शक्नोति। चन्द्रयाने एतेषां संस्काराणां दृष्ट्वा देवाः मन्त्रमुग्धाः अभूवन्। एतादृशं किम् अपश्यन् देवर्षि नारद? पृथिवीतः निष्क्रम्य चन्द्रयानेन पृथिव्याः परिक्रमा कृता। एवं तु चन्द्रे पाद निक्षेपणात् पूर्वम् अपि चन्द्रस्यापि परिक्रमा कृता। आम् एतादृशीं विनम्रतां विलोक्य देवाः आश्वस्ता अभूवन् यत् चन्द्रयानेन सह असुरशक्तेः नास्ति। अरे एषा परिक्रमा तु गुरुत्वाकर्षणस्य उपयोगार्थं कृता आसीत्। प्रभोः परिक्रमां कृत्वा अपि वयं तस्य गुरुत्वाकर्षणस्य आनन्दम् अनुभवामः। नारायण नारायण जीवनं सफलम् अभवत्। शुभरात्रि। अधुना प्राप्त सूचना अनुसारेण प्रज्ञानः पूर्णरूपेण सुप्त अवस्थायाम् आगतः। अनेन सहैव आवाम् आकाशः अग्नि च अग्रिम सुप्रभात बेलायां पुनः मेलनस्य प्रतिश्रुतेन सह आज्ञां प्रार्थयामि। स्वस्य प्रभावो दृष्टः भवद्भिः। वेदस्य ज्ञानं श्रेष्ठं ज्ञानम्। नारायण नारायण पुनः एतादृक् ब्रह्माण्डीय घटनया सह देवलोकस्य दर्शनम् अवश्यं करिष्यामः। वयमपि सम्भाषण वर्गस्य अत्रैव समापनं कुर्मः। चन्द्रे सम्भाषण शिबिरं पञ्जीकरणं कर्तुं न विस्मरन्तु। सर्वेभ्यो नमो नमः।
नमो नमः नमो नमः नमो नमः नमो नमः नमो नमः नमो अहम नमः। उज्जैन नगरतः इंदूर नागर अस्मि। एतस्मिन् नाटके चन्द्रमन्थनम् अहम् अध्यापिकायाः भूमिका निर्वहामि। अधुना सर्वे छात्राः स्वपरिचयं ददातु। अहं मानसी शाह मुम्बईतः। अहं प्रियंका व्यास मंदसौरतः। अहं रिद्धि गांधी मुंबईतः। अहं सोहमश्री शर्मा अस्ति। अहं वीरभूमे उदयपुर नगरे वसामि। अहम आरती गांधी मुंबई नगरतः। अहं चंद्रकला यादव जावरा नगरतः। नमो नमः सुरेश गुप्ता अयं मुंबई निकषा ठाणे नगरतः। नमो नमः निधि सिंह इंदौर नगरे वसामि। अहम उषा गांधी मुंबईतः। कुसुम जैन अहमदाबादतः। पञ्जीकरणस्य कृते शीघ्रं सम्पर्कं करोतु 8887156030।